द्वादश सर्गः सतस्य मध्ये भवनस्य संस्थितो लतागृहांश्चित्रगृहान् निशागृहान् जगामसीताम् प्रति दर्शनोत्सुको न चैव ताम् पश्यति चारुदर्शना स चिन्तयामासतो महाकपिः प्रियामपश्यन् पश्यन् रघुनन्दनस्य ताम् ध्रुवम् न सीता द्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली साराक्षसानां प्रवदेन जानकी, स्वशील संरक्षण तत्परा सती अनेन प्रति कर्मणा हता भवे दार्यपथे परे स्थिता विरूपरूपा विकृता विवर्चसो महानना दीर्घ विरूप समीक्षता राक्षसराजयोषितो राजयोषितो वया विनष्टा जनकेश्वरात्मजा सीतामदृष्ट्वा जलवाप्य पौरुषम् विरुत्य कालम् सह वानरैश्चिरम् नमेस्ति सुग्रीव समीपगागतिः गतिः सुतीक्ष्णदण्डो बलवांश्च वानरः दृष्टवन्तः पुरम् सर्वम् दृष्ट्वा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः नु सर्वे गतम् वक्ष्यन्ति सङ्गताः गत्वा तत्र त्वया वीर किम् कृतं तद्वदस्वनः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजा ध्रुवम् प्रायमुपासिष्ये कालस्य व्यधिवर्तने किंवा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सः गतम् समागताः अनिर्वेदश्रियो मूलम् अनिर्वेदः परम् सुखं भूयस्तत्र विचेष्यामि न यत्र विचयः कृतः अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः करोति सफलं जन्तोः कर्म यच्च करोति सः तस्मादनिर्वेदकरम् यत्नम् चेष्टेऽहमुत्तमम् अदृष्टांश्च विचेष्यामि देशान् रावणपालितान् आपानशाला विचिताः तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूयः क्रीडागृहाणि च निष्कुटान्तरथ्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विजेतुमुपचक्रमे भूमि गृहांश्चैत्य गृहान् गृहातिगृहकानपि ग्रिहा उत्पतन्निपतं तिष्ठन् गच्छन् पुनः क्वचित् अपवृण्वंश्च द्वाराणि कपाटान्यवघट्टयन् प्रविशन्निष्पतं प्रपतन्नुत्पतन्निव सर्वमप्यवकाशं स विचचार महाकपिः चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते रावणान्तः पुरे तस्मिन् यम् कपिर्न जगामसः प्राकारान्तरवीथ्यश्च वेदिकाश्चैत्यसंश्रयाः श्वभ्राश्च पुष्करिण्यश्च सर्वम् तेनावलोकितम् राक्षस्यो विविधाकारा विरूपा विकृतास्तथा दृष्टा हनुमता तत्र नतु सा जनकात्मजाधर द्रष्टा हनुमतान्दिनी नागकन्यावराः पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र नतु सा जनकात्मजा प्रमथ्यराक्षसेन्द्रेण नागकन्या बलादृताः द्रष्टा हनुमता तत्र रसा जनकनन्दिनी सोऽपश्यं स्थामः बाहुः वरस्त्रियः विषसादमः बाहुः हनुमान् मारुतात्मजः उद्योगम् वानरेन्द्राणाम् लवणम् सागरस्य च व्यर्थम् वीक्षानिलसुतः चिन्तां पुनरुपागतः अवतीर्य विमानाच्च हनुमान् मारुदात्मजः चिन्तामुपजगामाथ शोकोपहतचेतनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे द्वादश सर्गः जानकीकान्तस्मरणं जय जय राम राम आञ्जनेय महाराजकी जय